मोक्षपराणि सर्वाणि अविद्यावद् विषयाणि सर्वाणि शास्त्राणि कर्मसु प्रवर्तते इत्यनेन लौकिकं कर्म उक्तशासः इत्यनेन वैदिकं कर्म एवञ्च लौकिकवैदिककर्मसु अविद्याकामतामेव अधिकम् एवञ्च ज्ञानस्य वैशिष्ट्यप्रतिपादकमन्त्राणां पारायणेन अथवा एकादशवैश्यकर्मण होम करणे अनुष्ठानेन च सर्वपापदाहः भवति अवश्यं भविष्यति अपि च अस्माभिः नाम अभीष्टकोपधानविषये अत्र परन्तु भवतां सर्वेषामपि तत्रैव तात्पर्यमिति ज्ञापयितुमेव एते मन्त्राः अत्रापि कश्चन भेदः भवति खलु एतादृश अनुष्ठानेनैव सर्वपापदाहे ज्ञानस्य प्राप्तिः ज्ञानेन मोक्षः इति सिद्धान्तः अवशिष्यते अतः तत्र आक्षेपाय एव अयम् इत्येव वक्तव्यम् एवञ्च ज्ञानस्य प्राधान्यं प्राशस्त्यं बोधयितुम् अदाह्यपापस्यापि दाहकत्वेन आत्मज्ञानप्रतिपादकमन्त्राणां ज्ञायते अभिषेकस्य विशेषः प्रायश्चित्तः प्रायश्चित्तमपि अस्माभिः कृतं पुनः पापबुद्धिः पापाचरणबुद्धिः न जायते वा वासनाक्षयः न भवति भविष्यति सूचितं ज्ञानस्यैव वासनाक्षयोपि आवश्यकः अविद्याकामतां कर्माणि एवं तत्त्वज्ञानं सम्पाद्य मुक्तो भवेत् శ్రీ లక్ష్మీకుమార శర్మ గారు జిల్లెలమూడి సంస్కృత కళాశాలలో విశ్రాంత ఆచార్యులు తర్కం వేదాంతం అలంకార శాస్త్రంని బాగా చదువుకుని పిహెచ్డి పట్టభద్రులు ఇప్పుడు చాలా మంచి ఉపాసకులు గణేశ ఆలయ నిర్మాతలు అని వాటిని నడుపుతున్నారు. కాంచీ కామకోటి మహాసంస్థానంలో అద్వైత వేదాంత పరీక్ష ఇచ్చి జగద్గురువుల వారి ప్రశంసని ఆశీస్సుల్ని పొందినటువంటి వ్యక్తి. शास्त्रे श्री गणेशाय ते नमः. सभायै नमः. अध्यक्षपादेभ्यः सभा संचालकेभ्यः विद्वत्प्रवरेभ्यः एतत् उपुलूरि ब्रह्मश्री कीर्तिशेष उपुलूरि गणपतिशास्त्री महाशयानां वेदशास्त्रपरिषदः एतत् महोत्सवस्य च सञ्चालकेभ्यः कार्यकर्तृभ्यः भूयो भूयः प्रणामाञ्जलिं समर्पयन् अद्य गुहाप्रविष्टाधिकरणम् इति अधिकरणम् अधिकृत्य यथामति किञ्चिदिव यथा कालञ्च विवक्षुरस्मि. तत्र ब्रह्मसूत्रेषु समन्वयाध्याये द्वितीयपादे तृतीयम् अधिकरणम् अस्ति. तत्र विषयवाक्यं भवति ऋतं पिबन्तौ सुकृतस्य लोके गुहां प्रविष्टौ परमे परार्थे परार्थे इत्यपि पाठः अस्ति. उभयथापि पाठः अस्ति. तत्र प्रभायां तावत् परार्थे इत्येव व्याख्यातुं क्वचित् एवमपि पाठः दृश्यते. परार्थे छायातपौ ब्रह्मविदो वदन्ति पञ्चाग्नयो ये च त्रिनाचिकेताः. अत्र रतम् अवश्यं भावि कर्मफलं पिबन्तौ सुकृतस्य लोके इति कारकसप्तमी अतः वर्तिनौ इति अध्याहार्यं भवति. सुकृतस्य लोके वर्तिनौ परमे परार्थे परस्य ब्रह्मणः अर्थयोग्ये स्थाने शरीरे वर्तमानौ छायातपवतु अत्यन्तविलक्षणौ कौचित् वर्तेते. ते पञ्चाग्नयो ये च त्रिनाचिकेताः इति एतद्वयमधिकृत्य एते वदन्ति इति विशेषणद्वयमपि दत्तम् अस्ति. प्रायशः ब्रह्मविदु
पञ्चाग्नयः ये च त्रिनाचिकेताः इति विशेषणद्वयं पञ्चाग्न प्रथमतः मया पूर्वपक्षानुसारेण पूर्वपक्ष उपस्थापनवेलायाम् आच्छाद्य एतद्वयमपि अस्ति। अतः अत्र विद्यमानानां लिङ्गानां ऋतपानकर्तृत्वादिलिङ्गानां सर्वेषामपि बुद्धिजीवयोः जीवब्रह्मणोश्च संगन्तुं शक्यत्वात् संगमयितुं शक्यत्वात् बुद्धिजीवौ अत्र प्रतिपाद्यौ वा अथवा जीवपरमात्मानौ प्रतिपाद्यौ वा इति संशयः भवति। संशयकं किम् इत्युक्ते संशयबीजं किमपि वक्तव्यं किल। यदैदम् अध्यात्मप्रकरणम् अतः प्रकरणनिर्दिष्टत्वात् कठोपनिषदि येयं प्रेते विजगित्सा मनुष्ये अस्ति चेके नायमस्ति इति चैके इति तत्र बुद्ध्यादिविलक्षणस्य जीवस्य जिज्ञासितत्वेन प्रतिपादितत्वात् बुद्धिजीवयोः विषये पृष्ठत्वात् तदभिप्रतिपाद्यं भवति। ततः अनन्तरम् अन्यत्र धर्मात् अन्यत्र अधर्मात् अन्यत्रास्मात् कृताकृतात् इति धर्माधर्म कृताकृत विलक्षण परब्रह्मणः अपि अत्र नचिकेतसः जिज्ञास्यत्वात् तदभिप्रतिपादनीयं भवति। एवञ्च प्रकरणतौल्यम् अत्र संशयकं भवति। अनन्तरं तत्र प्रकरणतौल्यम् अत्र संशयकं भवति। परन्तु अत्र आक्षेप्ता इति इत्यादिना कश्चित् ग्रन्थः उपक्रान्तः भाष्ये। परम् अत्र संशये एव नोपपद्यते। द्वैकोटिकः संशयः तत्र बुद्धिजीवौ इति वा जीवपरमात्मानौ इति वा वक्तव्यः। विकल् इति कृत्वा तात्पर्येण यदि बुद्धिजीवौ इति पक्षः तर्हि बुद्धेर्विलक्षणः जीवं प्रतिपाद्यते स च प्रतिपादनीयः येजं प्रेते इति पृष्टः। यदि जीवपरमात्मानौ इति पक्षः तर्हि जीवादिलक्षणं परमात्मानं प्रतिपाद्यः सोऽपि प्रतिपादनीयः अन्यत्र धर्मात् पृष्टः। अतः एवं संशयबीजं तावत् उक्तं भवति। संशयविषयः कः इत्यपि उक्तं। संशयविषयः विषयस्य पर्यवसानं कुत्र? भोः तथा न उभयोरपि अनुग्राहकं प्रकरणम्। उभयोरपि तस्मिन् प्रकरणे कठवल्यां जीवः अपि जिज्ञासितः परमात्मा अपि जिज्ञासितः। अतः उभयोरपि अनुग्राहकत्वेन शास्त्रिणः एवमेव बुद्धिजीवौ एका कोटिः अथवा बुद्धिः इति एका कोटिः न बुद्धिजीवौ जीवपरमात्मानौ तथा विषयद्वयस्य एकस्यां कोटौ प्रवेशे फलं सत्यं प्रतिपाद्यते। यः बुद्धिजीवौ यद्यपि प्रविष्टौ तथापि बुद्धेर्विलक्षणः जीवः तत्तु मया प्रथमतया उक्तं। बुद्धेर्विलक्षणः बुद्ध्यादिलक्षणः जीवः प्रतिपाद्यः इति मया प्रथमतया उक्तं। कोटिविषये भवतु इदानीं भवद्भिः प्रक्रान्तः इदानीं तैः प्रक्रान्तः विषयः द्विकोटिकसंशयो भवति। अयं संशयः एव न भवितुमर्हति। संशयः एव न भविष्यति। कुतः इत्युक्ते यदि बुद्धिजीवो इति पक्षः दृश्येत तत्र बुद्धेः अचेतनत्वात् अचेतनायाः बुद्धेः ऋतपानकर्तृत्वं न सम्भवति। एवम् अनश्नन्नन्यः अभिजातसीति इति प्रतिषेधात् परमेश्वरस्यापि
वृषभानकर्तृत्वं नास्ति तत्कोट्यन्तरेपि वृषभानकर्तृत्वं नास्ति अतः बुद्धिजीवौ वा जीवपरमात्मानौ वा इति तौ इत्यत्र ऋतुपानस्य भाविकर्मफलस्य कर्तृत्वं तावत् जीवे अस्ति परमेश्वरे तु ऋतुपानकर्तृत्वं नास्ति एवं बुद्धौ सः परमेश्वरः पाययिता एव भवति ऋतस्य फलस्य पाता परमेश्वरः न भवति एवं पाने साधनमेव भवति बुद्धिः न तु पाता भवति अतः ऋतुपिबन्तौ इति कथं वा अत्र सङ्गच्छते इत्युक्ते तत्र अजहल्लक्षणया अयमर्थः उपपादनीयः प्रकारः एवं विवक्षाकारकाणि भवन्ति इत्यादि प्रक्रियां विवृत्य अन्यः प्रकारः एवं प्रकाराः तत्र परामृष्टाः सन्ति तत्र छत्रिन्यायस्य उपपादने एकं छत्रं धृत्वा तेन सह अन्येषु गच्छत्सु इत्यत्रैव स्वार्थं गङ्गायां दोषः इत्यत्र स्वार्थं परित्यज्य लक्षणः प्रवर्तते अत्र तु स्वार्थम् अपरित्यज्यैव लक्षणायाः प्रवृत्तौ लक्षणायाः प्रवृत्तेः छत्रि अच्छत्रिणौ उभावपि यथा लक्ष्येते एवमेव अत्र पिबन्तौ इति पाधातुः शत्रुप्रत्ययः इति द्वयमस्ति यत्र लक्षणानि न क्रियते सोपपक्षः इत्युक्ते प्रकृत्या विवक्षते यावता पर्याप्तं तावता तद्विषये भवतु लक्षणा अस्ति यथा चित्रिन्याये चित्रिणः यान्ति तत्र केचन शङ्काः छत्रिसमुदाये एकसाधनवाहिकेन समुदाये लक्षणा भवति तथा अभिवत् समुदाये विवच्छब्दस्य लक्षणा भवति लक्षण तत्र सम्भूय मया अयं प्रश्नः उपस्थाप्यते अभिवन्मपि विवच्छब्दे इष्टकानां वाच्यत्वेपि असृष्टिमन्त्राः ये सन्ति तन्मन्त्रोपधेय इष्टकावाचित्वमपि तत्र यथा स्वीक्रियते तद्वत् इत्यपि उदाहरणान्तरं तत्र सामान्यतः किञ्चित् परामर्शं तत्र छत्रिन्यायः वैदिक उदाहरणं दत्तं तत्र सृष्टिः इत्यत्र तद्वान् आसाम् उपधानः इति इष्टकासु मतुको लुक्च इति अनुशासनात् उपधेय इष्टकासु मन्त्रकरणक उपधेय इष्टकासु मतुप्रत्ययः मतुप्रत्ययस्य लुक्च भवति इत्यपि प्रतिपादितं परम् अत्र कल्पतरुगारैः तावत् किञ्चिदिव उपपादितम् अस्ति सृष्टि आनर्थक्य सृष्टिरुपदधाति इत्यत्र असृष्टिमन्त्रकरणक उपधेय इष्टिकावाचित्वं किमर्थं स्वीकार्यं भवति इति कश्चित् प्रश्नः तत्र सृष्टिः उपदः एकयास्तुवत प्रजा अधीयन्त प्रजापति रथिपतिरासीत् त्रिषुतिरसृज्यता इति सृष्टि असृज्यता इति सृष्टिमन्त्राः सृष्टिपदलिङ्गिताः मन्त्राः तत्र सन्ति स्थावकाः इष्टकानां स्थावकाः मन्त्राः सन्ति ते च सृष्टि मन्त्राः
14 सृष्टिमन्त्राः अन्ये 3 असृष्टिमन्त्राः सृष्टिरुपदधाति इति वाक्ये उद्देश्यविषयभावः कथम् इत्युक्ते सृष्टिमन्त्रोपधेय इष्टका उद्देशेन किं विधीयते उपधानं विधीयते सृष्टिमन्त्रोपधेय इष्टकोद्देशेन इत्यत्र अनुवाद्यस्वरूपे पुनः उपधेय इत्यत्र उपधानमस्ति तदुपधानं कथं प्राप्तमिति शङ्का जायते अतः तादृश उपधानस्य सिद्ध्यर्थं कश्चित् प्रयत्नविशेषः अन्यथा अन्योन्याश्रयदोषापत्तिः स्यात् अनुवाद्यस्वरूपस्य अवगतौ सत्यां विधेय उपधानस्य सिद्धिः विधेय उपधानस्य सिद्धौ सत्याम् अनुवाद्यस्वरूपसिद्धिः इति अन्योन्याश्रयदोषः भवति तादृश अन्योन्याश्रयदोषवारणाय कश्चित् विधिः अवान्तरतया कल्पनीयः यत् मन्त्रैः इष्टकाः उपधेयाः इति अवान्तरतया मन्त्रैः इष्टकाः उपधेयाः इति यदि कल्प्येत तदा सृष्टिमन्त्रैः इष्टकाः उपधेयाः इति वक्तव्यं वा असृष्टिमन्त्रैः उपधेयाः इति वक्तव्यं वा इत्युक्ते यदि सृष्टिमन्त्रैः इष्टकाः उपधेयाः इत्युच्येत तदा असृष्टिमन्त्राणां वैलक्षण्यम् असृष्टिमन्त्रैः उपधेयाः इष्टकाः उपधेयाः इत्युक्ते सृष्टिमन्त्राणां वैलक्षण्यम् एवं वैलक्ष्यपरिहाराय सृष्टि असृष्टि समुदाये तत्र लक्षणा स्वीकर्तव्या भवति परम् अत्र पुनर्विधानं किमर्थम् इत्युक्ते बहुपराक्रान्तमत्र परिमलकारैः पुनः सृष्टिः उपदधाति इति उपधानविधानं किमर्थम् इत्युक्ते तत्र पूर्वपक्षावसरे तैः प्रतिपादितम् उपधान एतेषां मन्त्राणाम् अनुवादघटकीभूत उपधानस्य कथं वा सार्थक्यम् इत्युक्ते इष्टिकानां ग्रहणे सार्थक्यम् इति पूर्वपक्ष निरूपणावसरे तैः उक्तं परन्तु अयं सिद्धान्तः न भवति तत्र किं कर्तव्यम् इत्युक्ते पुनः उपधानविधानं किमर्थम् इत्युक्ते यां काञ्चित् ब्राह्मणवतीम् इष्टिकाम् आगच्छतु तां मध्यमायां चितौ आगच्छ इति तत्र अस्ति नाम एतत् आवश्यकता भवति तर्हि उपधानं सिद्धं खलु पुनः विधानं किमर्थं चेत् चैनेन आक्षिप्त उपधानं अत्र अनुज्यते नैव नास्ति स्वीकरणानन्तरम् उपधानविषये मन्त्रं वर्तते खलु भवतु अस्य प्रतिपादने तात्पर्यं किम् इत्युक्ते चैत्रन्यायस्य लोके चैत्रन्यायः उदाहृतः वैदिकः दर्शयितुं सृष्टिरुपदधाति इति वाक्यं स्वीकृतमस्ति अजहल्लक्षणा आवश्यकी अजहल्लक्षणायाः उदाहरणान्तरं सृष्टिरुपदधाति इति वाक्यम् एवञ्च तिबन्तौ इत्यत्र धातु कुत्रलक्षणा इदानीं कुत्रलक्षणा इत्युक्ते गुणेत्वन्यायकल्पना इति न्यायः बाधाधावेव लक्षणा पायने पायने च लक्षणा पायनक्रियायां तु तस्य स्वाधीनः परमत्र आक्षेपः भवति पायनक्रिया अत्र शब्देन न निर्दिष्टा किल शब्देन अनुक्तौ पायनक्रियाय स्वतन्त्रकर्ता इति
अनुशासने सत्यपि एतादृशव्यवहारः कथं सङ्गच्छते इत्युक्ते मीमांसकेषु काचित् मर्यादा गुरुभिः उपदिष्टा अस्ति। तत्र समभिव्याहारबलात् यथा आख्यातस्य प्रवृत्तिसामान्ये शक्तावपि तत्तत् प्रवृत्तिः विशेषरूपेण भासमाना तावत् या प्रवृत्तिः विशेषरूपेण भासमाना प्रवृत्तिः समभव्याहारलब्ध्या यथा भवति उक्तं किल मृदम् आहर पात्रं करोमि इत्युक्ते तत् पात्रं उत्पात्रं वा अन्यपात्रं वा इति सन्देहे सति समव्याहारात् अतः प्रेरणकर्तृत्वस्यापि तत्र शत्रुप्रत्ययेन अभिधाने सति अर्थात् एतत् पायनमेव भवति इति कृत्वा तत्र पायनं लक्षणां विनैव सिद्ध्यते इति अन्यः समव्याहारः अत्र अस्ति। अत्र कः तत्र तावत् मृदमाहार पात्रं करोमि इत्युक्ते मृदमाहार इति समव्याहारः अस्ति। अत्र ऋतं पिबन्तो इत्यस्य समव्याहारः कः समव्याहारः इत्युक्ते सहोच्चारणम् एकम् अत्र सहोच्चारणम् एकं सान्निध्यरूप समव्याहारः इत्यपि केचित् कथयन्ति वाक्येषः तादृशवाक्येषः तु एवं वक्तुं शक्यते। अतः बाधातोः लक्षणाभिनैव वाक्यार्थनिर्वाहः अयं द्वितीयः पक्षः। अनन्तरं विवक्षादकारकाणि भवन्ति इति कश्चित् सिद्धान्तः प्रसिद्धः अस्ति। तत्र भाष्यकारैस्तावत् येषांसि पचन्ति इत्यत्र कर्तृत्वोपचारदर्शनात् इति पङ्क्तिः तत्र करणे कर्तृत्वोपचारः इति कर्मकर्तृप्रक्रिया तथा करणे कर्तृत्वोपचारः इति पदं प्रयुक्तं भाष्यकारैः। तैः उक्तां शैलीम् अनुसृत्य प्रायशः सा लक्षणा एव भवेत् इति मम आभाते। उपचारः इति किमर्थं आरोपम् इत्युक्ते यदा आरोपः तदा लक्षणायाः अवकाशः अस्ति वा लक्षणां विना निर्वाहः भवति। यदा यदीयो व्यापारः धातुना भिधीयते तदा स कर्ता